श्रीगुरुभ्यो नमः। हरिः ॐ। आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेना देवो याति भुवनानि पश्यन्। आदित्याय नमः। ॐ अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् आदित्यस्य अधिदेवता अग्नये नमः। ॐ कद्रुद्राय प्रजेतसे मेळुष्टमाय तव्यसे वोचेमशन्तमं हृदे आदित्यस्य प्रत्यधिदेवतां रुद्राय नमः। ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्ण्यम् भवावाजस्य सङ्गथे। ॐ अप्सु मे सोमो अब्रवेदन्तर्विश्वानि भेषज अग्निं च विश्वशम्भुवमापश्च विश्वभेषजीः। सोमस्य अधिदेवताभ्यः अद्भ्यो नमः। ॐ गौरेर्मिमाय सलिलानि तक्षत्येकपदे द्विपदे सा चतुष्पदे अष्टापदे नवपदे बभूवुषे सहस्राक्षरा परमे व्योमन्। सोमस्य प्रत्यधिदेवतां गौर्ये नमः। ॐ अग्निर्मूर्धा दिवः ककुत्पतिः पृथिव्या अयम् अपाम्रेतांसि जिन्वते अङ्गारकाय नमः। ॐ स्योना पृथिवी भवान् रक्षरा निवेशनि यच्छान्नः शर्म सप्रथाः। अङ्गारकस्य अधिदेवतां पृथिव्यै नमः। ॐ कुमारं माता युवतिः समुब्धं गुहा बिभर्ति न ददाति पित्रे अनेकमस्य नमिनज्जनासः पुरः पश्यन्ति निहितमरतो। अङ्गारकस्य प्रत्यधिदेवतां स्कन्दाय नमः। ॐ उद्बुद्यध्वं समनसः सखायः समग्निमिन्ध्वं बहवः सनेलाः दधिक्रामग्निमुषसं च देवीमिन्द्रावतोपसे निह्वयेवः। ॐ बुधाय नमः। ॐ इदं विष्णुर्विचक्रमे त्रेधानि दधे पदं समोऽह्मस्य पांसुरे बुधस्य अधिदेवतां विष्णवे नमः। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो वृत्वात्यतिष्ठद्दशाङ्गुलम् बुधस्य प्रत्यधिदेवतां पुरुषाय नमः। ॐ बृहस्पते अतियधर्यो अर्हाद्युमद्विभाति क्रतुमज्जनेषु यद्दीदयच्चवसरुत प्रजात तदस्मासु द्रविणं धेहि चित्रम् बृहस्पतये नमः। ॐ इन्द्रश्रेष्ठाधिद्रविणानि धेहि चित्तिं दक्षस्य सुभगत्वमस्मे। कोशं रयीणामरष्टिं तनूनां स्वात्मानं वाचः सुदिनत्वह्नाम् बृहस्पतेरधिदेवताम् इन्द्राय नमः। ॐ ब्रह्मणा ते ब्रह्मयुजायुनज्मि हरे सखाय सधमाद आशु स्थिरं रथं सुखमिन्द्राधितिष्ठन् प्रजानन् विद्वान् उपयाहि सोमम् बृहस्पतिप्रत्यधिदेवतां ब्रह्मणे नमः। ॐ शुक्रं ते अन्यद्यजतं ते अन्यद्विषुरूपे अहनेद्यौरिवासि
विश्वाहिमाया अपसि स्वधावो भद्रादे पूषन्निहरातिरस्तु शुक्राय नमः इन्द्राणी मासु नारिषुः सुभगामहमश्रवम् न ह्यस्या अपरं च न जरसा मरते पतिर्विश्वस्मादिन्द्र उत्तरः शुक्रस्य अधिदेवतामिन्द्राण्यै नमः ॐ इन्द्रं वो विश्वतस्परिभवामहे जनेभ्यः अस्माकमस्तु केवलः शुक्रस्य प्रत्यधिदेवताम् इन्द्राय नमः ॐ शमग्निरग्निभिः करच्छन्नस्तपतु सूर्याः शंवातो वात्वरपा अपसृधाः शनैश्चराय नमः ॐ प्रजापतेन त्वदेतान्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयं स्यामपतयोरयीणाम् ॐ शनैश्चरस्य अधिदेवतां प्रजापतये नमः ॐ यमाय सोमं सुनुत यमाय जुहुता हविः यमं ह यज्ञो गच्छत्यग्निदोतो अरं कृतः ॐ शनैश्चर प्रत्यधिदेवतां यमाय नमः ॐ कयानश्चित्र आभुवदूते सदा वृधः सखा कयाशचिष्ठया भृता राहवे नमः ॐ आयङ्गौः कृष्णिरक्रमीत सदन्मातरं पुरः पितरं च प्रयन् स्वाहा ॐ राहोरधिदेवतां सर्पाय नमः ॐ परं मृत्यो अनुपरे एहि पन्थां यस्ते स्व इतरो देवयानात् चक्षुष्मते शृण्वते ते ब्रवीमिमानः प्रजां रेरिषोमोत वीरान् राहोः प्रत्यधिदेवतां मृत्यवे नमः ॐ केतं कृण्वन्न केतवे पेशो मर्या अपेशसे समुषद्भिरजायथाः केतवे नमः ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह स बुद्ध्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विवाह केत्वधिदेवतां ब्रह्मणे नमः ॐ सचित्रचित्रं चितयन्तमस्मे चित्रक्षत्रचित्रतमं वयोधाम् चन्द्रं रयिं पुरुवीरं बृहन्तं चन्द्रचन्द्राभिर्गृह्णते युवस्व केतुप्रत्यधिदेवतां चित्रगुप्ताय नमः अधिदेवता प्रत्यधिदेवता सहित आदित्यादिनवग्रहदेवताभ्यो नमः शान्तिः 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 हरिः ॐ